नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। नीट प्रश्नपत्र उपक्रमे प्रक्षोभं कृतवतां कोक्रोच जनतादलसङ्घानाम् आश्वासकरवार्ता एव समागता। केन्द्र शिक्षा मन्त्री धर्मेन्द्र प्रधान महोदयः स्वस्थानात् त्यागपत्रम् अदात्। कर्णाटकराज्ये बेङ्गलूर दक्षिण तालूक् देशे कग्गलपुरग्रामे परिसर ग्रामप्रदेशे च श्री श्री रविशंकर महोदयस्य आर्ट ऑफ लिविंग संघः इतर संघाश्च सर्वकारभूमिम् अनधिकृतरीत्या सम्पादितवन्तः इति व्यवहारे कर्णाटकसर्वकारः अन्वेषणार्थं विशेषसंघं नियुक्तवान् अस्ति। मासत्रयाभ्यन्तरे अस्मिन् विषये अन्तिमनिर्णयं कर्तुम् अन्वेषणसंघं प्रति कर्णाटकसर्वकारः निरदिशत्। भूराजस्वनियमः अनधिकृतभूमिसम्पादननिरोधनियमश्च अन्वेष्टुम् एव राजस्वमन्त्रिणः कार्यालयः निर्दिशति स्म। अम्मान् आदित्य बिश्वास् महोदयस्य नेतृत्वे वरिष्ठराजस्वकर्मकराः भूरेखाकर्मकराः च अन्वेषणसंघे अन्तर्भवन्ति। फिफा विश्वपादकन्दुकस्पर्धायाः पश्चात् अर्जेण्टीना पादकन्दुकसंघं विरुध्य वित्तारोपणाः आविर्भवन्ति। अर्जेण्टीना पादकन्दुकसंघः संप्रयोजकद्वारा लब्धानि शतकोटिशानि डॉलर मूल्यानि अमेरिका वित्तालयद्वारा अनधिकृतरीत्या सम्पादितानि इत्येव व्यवहारः। निजस्थितिं परिशोधयितुम् अमेरिका फेडरल एजेंसी FBI अन्वेषणं प्रख्यापयति स्म। मा किं 900,200 कोटि रूप्यकाणि एव व्याजरीत्या अर्जेण्टीना पादकन्दुकसंघः सम्पादयति इत्येव व्यवहारः। प्रमुख अमेरिका वित्तालय खाताद्वारा सर्वकारं वञ्चयित्वा अनधिकृतरीत्या धनसमाहरणम् अकरोत् इत्यस्मिन् विषये एव FBI संघस्य अन्वेषणनिर्णयः। तथापि वार्तामिमां विरुध्य अर्जेण्टीना पादकन्दुकसंघः। धन्यवादः।